कदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सिते कदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं
भवेदेकवरप्रसादा सुवर्णवर्णसुन्दरं सितेकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् चामरं गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवम् प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादा सुवर्णवर्णसुन्दरं सितेकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् चामरं गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवम् प्रबुद्धचित्तरञ्जकं
चित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सितेकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सितेकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम्
महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवम् प्रबुद्धचित्तरञ्जकम् प्रमोदकर्णचालकम् अनन्यभक्तिमानवम् प्रचण्डमुक्तिदायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सिते कदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवम् प्रबुद्धचित्तरञ्जकम् प्रमोदकर्णचालकम् अनन्यभक्तिमानवम् प्रचण्डमुक्तिदायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सिते कदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम्
षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यवित्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सितेकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डित प्रचण्डचारुचामरं गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यवित्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सितेकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम्
प्रशोभिताङ्घ्रियुष्टिकम् प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सितेकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम्
भवेदेकवरप्रसादा सुवर्णवर्णसुन्दरं सितेकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादा सुवर्णवर्णसुन्दरं सितेकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं
प्रबुद्धचित्तरञ्जकम् प्रमोदकर्णचालकम् अनन्यभक्तिमानवम् प्रचण्डमुक्तिदायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सितेकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डित प्रचण्डचारुचामरं गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सितेकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डित प्रचण्डचारुचामरं गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम्
भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवम् प्रबुद्धचित्तरञ्जकम् प्रमोदकर्णचालकम् अनन्यभक्तिमानवम् प्रचण्डमुक्तिदायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सितेकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डित प्रचण्डचारुचामरं गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवम् प्रबुद्धचित्तरञ्जकम् प्रमोदकर्णचालकम् अनन्यभक्तिमानवम् प्रचण्डमुक्तिदायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सितेकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम्
महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवम् प्रबुद्धचित्तरञ्जकम् प्रमोदकर्णचालकम् अनन्यभक्तिमानवम् प्रचण्डमुक्तिदायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सिते कदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डित प्रचण्डचारुचामरं गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवम् प्रबुद्धचित्तरञ्जकम् प्रमोदकर्णचालकम् अनन्यभक्तिमानवम् प्रचण्डमुक्तिदायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सिते कदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम्
कर्मसुश्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवम् प्रबुद्धचित्तरञ्जकम् प्रमोदकर्णचालकम् अनन्यभक्तिमानवम् प्रचण्डमुक्तिदायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सितेकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डित प्रचण्डचारुचामरं गृहे प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसुश्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवम् प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवम् प्रचण्डमुक्तिदायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात् सुवर्णवर्णसुन्दरं सितेकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुरानम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियुष्टिकं प्रभातसूर्यसुन्दरां वरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजम्
प्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टकर्मसु श्रितं भजामि तुन्दिलम् मदौघलुब्धचञ्चलालिमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेदेकवरप्रसादात्।